मन्द्राचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थम् सर्वालङ्कारजगतं नवघनरुचिरं संजगतं जाग्रजेनं भद्राया वामभागे रथचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यम् संसारवेशं स्वजनपरिवृतं ब्रह्मदारो स्मरामि। सन्दाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्वेद्यानगम्यम् वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। कस्तूरितिलकं ललाटपटले वक्षस्थले कौस्तुभ्यम् नासाग्रे गजमौक्तिकं करतले वेणुकरे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललिते कण्ठैश्च मुकुतावळे गोपस्त्रे परिवेष्टितं विजयते श्रीगोपाल चूडामणि, श्रीगोपाल।